यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिने सुरसित इह वायुमती जलशयने श्रियन्धराज सत्यन्ध परिमेदिनी स्वपरिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधव प्रियां लक्ष्मी प्रियसखीं देवीं नमाम्यच्युतवल्लभां धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रवण अमृतस्य गोपा पुण्यामस्य उपसृणामि वाचम् महीं देवीं विष्णुपत्नी मजोर्या यदि मे नागं हविषा दामः यथा विष्णुरुगाय चक्रमे महेन्द्रिवं पृथिवीमन्तरिक्षम् अज्राणैते स्रव इच्छमाना वन्यगश्लोकं यजमानाय कृण्वति गृणाहि घृतवती सवितराधिपत्यै पयस्वतेरन्तिराशानो अस्तु ध्रुवादिशां विष्णु पत्न्यघोरा शेषनासहसो यामनोता बृहस्पतिर्मातरे स्वदभाय सन्धवानावाता अभिनो गृह्णन्तु जम्बोदिवो धरुणपृथिव्या अस्य शाना जगत विष्णुपत्नी सन्नो मित्रः संवरुणः सन्नो भवत्पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्देवाय त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्य वरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं
ब्रह्मावादिश प्रथमवादिश सत्यमवादिश तन्मामवेद तद्वक्तारमावेद आवेद्वक्तारम् ॐ शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीत मास्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाजयाजोदिताय जानुदिता तस्यै वाजे नमो नमो वाजे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदेभ्यो मामृषय मन्त्रकृतो मन्त्रपतय परधर्महमृषे मन्त्रकृतो मन्त्रपरे परदा वैश्वदेवी पाचमज्जासकं शिवामदस्ता ज्येष्ठा देवेभ्यः शर्ममे शर्म पृथिवी शर्म विश्वमिदं जगतो शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तरण मे प्रजायै पशो न भूयादुपस्तरणमहं प्रजायै पशो न भूयासं प्राणापानो मृत्योर्मापादं प्राणापानौ मामहाशिष्टं मधुमनेष्ये मधुजनेष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमध्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं देवा अवन्तु शोभायै पितरो नुमदन्तु शान्ति शान्ति शान्तिः अच्छयोर वृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ध्वन्दिगातु भेषज
स्वस्पदे ॐ शान्ति शान्ति शान्तिः सन्नो वातः पवताम् मातरिश्वासन्नस्तपतु सूर्यः निशम्भवन्तु न सगोराद्रे प्रतिधीयता समुषानोऽप्यच्छतु समादित्य उदेतु नः शिवानस्यन्तमा भव सुमृडि का सरस्वती मादेव्योमसन्दृशे स्वशिवास्त्वमध्वास्तुमन्तो भूयास्ममावास्तो छेत्स्वशवा तस्य भूयात् योऽस्मान् द्वेष्टियं च भयम् विष्मः प्रतिष्ठासे प्रतिष्ठावन्तो भूयात् मम प्रतिष्ठायाश्छत्स्मह्य प्रतिष्ठः स भूयात् योऽस्मान् वेष्टियं च भयम् विष्मः वादवाहि भेषज वादवाहि यद्रपः स्वगं हि विश्वभेषज देवानां दूतयीयसे विमौ वादौ वाद आसिन्धरापर पतः दक्षं मे अन्य आवातु परा न्यवातु यद्रपः यदतो वादते गृहे मृदस्य निधिर्हितः ततो न देहि जीवसे ततो न देहि भेषजम् ततो नमः आवहवाद आवादु भेषजम् सम्भर्मय भर्न हृदय प्रणायोगं सितारिषत् इन्द्रस्य गृहोसितं त्वा प्रपद्ये सघो शाश्वः सहयन्मे अस्ति तेन भो प्रपद्ये भव भव प्रपद्ये सुभ प्रपद्ये भो भव सुभ प्रपद्ये वायं प्रपद्येन देवता प्रपद्ये स्मानमखनं प्रपद्ये प्रजापते ब्रह्मकोश ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नय पर्वताश्च यया पादस्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानौ मृत्योर्मापदं प्राणापानौ मामाहारिष्ठ मयि मेधाम्
प्रजा मय्यग्निस्ते दधातु मयि मेधा मयि प्रजा मयेन्द्रियं दधातु मयि मेधा मयि प्रजा मयि प्रजा दधातु यभिरक्तभिः परिपातमस्मान्नरेष्टेभिरश्विना सौभागेभिः तन्नो मित्रो वरुणो मामहन्तामदिति सिन्धुः पृथिवी उदद्यौः गजानश्चित्र आभुवदोति सदा वृधः सखा कयाजज्येष्ठया वृदा अस्त्वा सत्यमदानां मगंहेष्ठमत्सदन्धसः दृढाचिदारुजे वसो अभीषु नः सखेन मविता जरितॄणा सदम्भवा श्रुतिभिः मया सुपर्णा उपसेदुरिन्द्रं प्रियमेधार्षयो नाधमानाः अबद्धान् तमोर्नो हि बोर्धि चक्षुर्ममध्यस्मान् निधयेव बद्धान् सन्नो देवीरभीष्टया आपो भवन्तु पीतये संयोरभिस्रव तु नः ईशानावार्याणां क्षयन्ते चर्षणेना अपोयाजामि भेषजाम् सुमित्रान आपवोषधयः सन्तु धर्मित्रास्तस्मै भूयासर्यस्मान् द्वेष्टियं च वय द्वेष्मः अबहिष्ठाम यो भुवस्तानवोर्जेत धातना महेरणाय चक्षसे यो वशिवतमोरस तस्य भाजयते हनः सदीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयथा च नः पृथिवी शान्ता सा निनाशान्ता सा मे शान्ता सुजगो शमयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तकं सुजगं शमयतु यो शान्ता सादिच्छेन शान्ता सा मे शान्ता सुजगो शमयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्जः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्ति
नक्षत्राणि सा तिरापशान्तिरोषधय शान्तिर्वनस्पतयः शान्तिर्गो शान्तिरजसा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः अयागो शान्त्या सर्व शान्त्यमह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्चक्रेश्च धृतिश्च तपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि तिष्ठन्तमनो तिष्ठन्तु मामाग श्रेश्चक्रेश्च धृतिश्च तपमेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मामाहाशिषुः उदायुषा स्वायुषो दोषधि नागो रसेनो पर्जन्यस्य शुष्मे नोदस्थाममृतागो अनो तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत् अस्येम शरदः शतं जीवेम शरदः शतं नन्दाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतको शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीता शाम शरदः शतं जो सूर्यन्दृशे यमुदगान् महतोर्नवात् विभ्राजमानः शरीरस्य मध्यात् समावृषभोलोहिता क्षसूर्यो विपश्चित् मनसा पुनातो ब्रह्मण ज्योतन्यसे ब्रह्मण आणेस्थ ब्रह्मण आवपनमसि धारितेय पृथिवी ब्रह्मण महीधारितमेनेन महदन्तरिक्ष दिवन्दाधार पृथिवीगं सदेवा यदहं वेद तदहं धारयामि ममद्वेदोऽधिविस्रसतु मेधामनीषे मा विशतागम् समीचे भूतस्य भव्यस्यावरध्यै सर्वमायुरयामि सर्वमायुरयामि आभिर्गेर्भिर्यदतो नमो नमाप्याय हरिभो वर्धमानः यदा स्तोत्रभ्यामहे गोत्ररुजासि भूयिष्ठभाज अधते स्यामा ब्रह्म प्रवादिष्म तन्नो सेतु ॐ शान्ति शान्ति शान्ति
श्यामः वर्णस्वरः आद्रबलं समसन्तानः जगदशिक्षा ध्यायः सह नौ यशः सहनौ ब्रह्मवर्चसम् अथादस्संहितायाम् उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधि प्रजमध्यात्मा आमासगोहित इच्छा चक्षते अथाधिलोके पृथिवी पूर्व रूपा जरत्तररूपा आकाश सन्धिः वायसन्धान इत्यधिलोकम् अथाधिज्योतिष अग्निपूर्व रूपा आदित्यवुत्तररूपा आपसन्धिः विद्युतसन्धान इत्यधिज्योतिषम् अथाधिविद्या आचार्य पूर्वरूपम् अन्देवास्योत्तररूपा विद्यासन्धिः प्रवचनगौ सन्धान इत्यधिविद्या अथाधिप्रजा माता पूर्व रूपा विदोत्तररूपा प्रजासन्धिः प्रजननगौ सन्धान इत्यधि प्रजा अथाध्यात्मा अधराहनो पूर्वरूपा उत्तराहनरुत्तररूपा वाक्सन्धिः जिह्वा सन्धान इत्यध्यात्मा इति मामहासंहिताः य एवमेतामः सगोहिता व्याख्यात वेदा सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेन नाद्येन सुवगेन लोकेन यश्छन्दसामृषभो विश्वरूपः छन्दोभ्यो झमृता सम्बभूव समेन्द्रमेधया स्पृणोतु अमृतस्य देवधारण भूयासाम् शरीरं मे विचर्षण यज्वा मे मधुमद्दमा कर्णाभ्यां भूरिविश्रुव ब्रह्मण घोषोऽसि मेधया पीतः श्रुतं मे गोपाय आवहं देवितं आना कुर्वाणाचिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे सृजमावह तमसां पशुभिः सह स्वाहा आमायन्तो ब्रह्मचारिण स्वाहा यशो जने सानि स्वाहा
सा निस्वाहा तन्त्वा भग प्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं द्वयमृजे स्वाहा यथा प्रवतायन्ते यथा मासा आहर्जराम् एवं मां ब्रह्मचारिणः धातरायन्तु सर्वदा स्वाहा प्रतिवेशसि प्रमाभाहे प्रमापद्य स्वाहा भूर्भुवस्सु परिदिवा एतास्तिस्रो या हृदयः आसामुहस्मैता चतुर्थी महाजमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवता भूरिति वा अयं लोकः भुवयेत्यन्तरिक्षं सुवरित्यसौ लोकः महयेत्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भव इति वायुः सुवरित्यादित्याः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगंषि महीयन्ते भूरिति वार्चः भुवयिति सामानि वरिति यजोगंषि महयिति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः सुपरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहि यन्ते भावायेताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो या हृदयः आयो वेद स वेद ब्रह्मा सर्वेऽस्मै देव बलिमावहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनो मयः अमृतो हिरण्मयः अन्तरेण तालुके य एषस्तन इव लम्पते सेन्द्रयोनिः यत्र सौकेशा तो विवर्तते व्यपाह्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणे आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पति चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा
चात्मप्राणारामं मन आनन्दम् शान्ति समृद्धममृतम् इति प्राचीनयो योपास्वा पृथिव्यान्तरिक्षं ज्योतिषवान्तरदिशाः अग्निर्वायुरादित्य चन्द्रमा नक्षत्राणि ओषधयो वनस्पतयाकाश आत्मा इत्यधिभूतम् अथाध्यात्मा प्राणो व्यानो पान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक् चर्ममागो सग्रस्रावास्थि मज्जा एतदधिविधाय ऋषिरवोचते पान्तं वा इदगो सर्वम् पाङ्गेनैव पाङ्गस्पृणोति ते ओमिति ब्रह्मा ओमितेदकं सर्वम् ओमित्येतदनु हृदयस्मवा अप्यो श्रावये चाश्रावयन्ति ओमिति सामानि गायन्ति ओगो सोमिति स प्राणि सगो सन्ति ओमित्यध्वर्य प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौदे ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मण प्रभक्षन्नः ब्रह्मोपप्नवानीते हैवोपाप्नोति भरतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अधिधयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचार धीतरः तपैति तपो नित्यः पौरुषेष्टिः स्वाध्याय प्रवचने एवेति नागौ मौद्गल्यः तद्धि तपस्तद्धि अहं वृक्षस्य पेरिवा कीर्तिः पृष्ठं गिरेरिव ऊर्ध्वपवित्र पाजिनेव स्वमृतमस्मि द्रविणगं सवर्चसा सुमेधामृतो क्षेत्रः इति त्रिसङ्गो
वचन वेदमनो स्याचार्यो देवासिन मनुषा ते सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः आचार्याय प्रियं धनमाहृत्य प्रजातन्तं मां व्यवत्सेत्सि सत्यान्न प्रमदितव्यम् धर्मान् प्रमदितव्यम् कुशलान्न प्रमदितव्यम् बोध्येन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि यानि सेवितव्यानि नायितराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नोयितराणि एके चास्मच्छ्रेयागंसा ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देया अश्रद्धया तेजम् श्रिया देया प्रिया देयम् भिया देया संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणा सम्मऋषिणः युक्ता युक्ताः अलोक्षधर्मगा आस्योः यथा ते तत्र वर्तेरन् तथा तत्र वर्धेथाः अथाभ्याख्यातेषु एतत्र ब्राह्मणा सम्मऋषिणः युक्ता युक्ताः अलोक्षधर्मगा आस्योः यथा ते तेषु वर्तेरन् तथा तेषु वर्धेथाः एष आदेशः एष उपदेशः तेषामेदोपनिषत् एतदनु शासनम् एवमुपासितव्या एवमुचै तदुपास्याम् सन्नो मित्रः संवरुणः शन्नो भव पर्यमा सन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मवादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत्
तद्वक्तारमा वेद आवेन्मा वे वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः मैडम